तद्धितप्रकरणम् अद्य अध्येतव्यम्। तद्धितप्रकरणे अस्माभिः किं किम् अधीतम्? तद्धितप्रकरणे अस्माभिः समर्थानां प्रथमाद्वा इति सूत्रम् अधीतम्। अनन्तरं प्राग्दिव्यतोन् इति सूत्रम् अधीतम्। अनन्तरं कानिचित् सामान्यसूत्राणि अधीतानि अस्माभिः। सामान्यसूत्राणि नाम प्राग्दिव्यतीयाः प्रत्ययाः कतिचित् अधीताः अस्माभिः। प्राग्दिव्यतीयाः प्रत्ययाः, प्राग्दिव्यतीयाः सामान्यप्रत्ययाः। कः अर्थः अस्य? प्राग्दिव्यतीयाः सामान्यप्रत्ययाः इत्यस्य कोऽर्थः इति चेत् तेन दीव्यति खनति जयति जितम् इति सूत्रात् पूर्वं ये प्रत्ययाः बहुषु अर्थेषु विहिताः ये प्रत्ययाः नैकेषु अर्थेषु विहिताः तस्य अपत्यं, सास्य देवता, तत्र जातः, तत्र भवः इत्येवमादयः ये अर्थाः निर्दिष्टाः तेषु सर्वेषु अर्थेषु एते प्रत्ययाः ये इदानीम् अस्माभिः पठ्यन्ते ते सामान्य रूपेण प्रवर्तन्ते। These are the common pratyayas which are enunciated in those meanings. तेषु तेषु अर्थेषु एते प्रत्ययाः प्रवर्तन्ते। भोः तत्तु करणीयम्। इदानीं मध्ये आगच्छन्ति, पश्यतु किं भवति इदानीं। मध्ये मध्ये आगच्छन्ति इदानीं। इदानीम् अस्माभिः दित्यदित्यादित्यपत्युत्तरपदान्यः इति सूत्रपर्यन्तं पठितं खलु? स्मरन्ति वा न वा? पुनः एकवारं स्मरन् पश्यतु। इदानीम् अन्यः कश्चित् आगतः पुनः। एवं विघ्नाः भवन्ति। एवं महोदय, पुनरेकवारं can you just go over that one please? किं? दित्यादित्य। तद् पुनः एकवारं वदामि पुनः। किन्तु इदानीं पुनः अन्यः कोऽपि आगच्छति पुनः। सूत्रम् अस्माभिः पठितं दित्यादित्यादित्यपत्युत्तरपदान्यः इति सूत्रं पठितं। दिति, अदिति, आदित्य एवं पत्युत्तरपदं यद् वर्तते प्रातिपदिकं। पत्युत्तरपदं नाम पतिशब्दः उत्तरपदं वर्तते यस्य प्रातिपदिकस्य। यथा गणपति इति शब्दः वर्तते, अधिपतिः इति शब्दः वर्तते, अधिपतिः, बृहस्पति इति शब्दः वर्तते। एतेषु सर्वेषु शब्देषु पति इति शब्दः उत्तरपदं वर्तते। तादृशाः ये शब्दाः सन्ति। एवं दिति, अदिति, आदित्य इत्येतेभ्यः प्रातिपदिकेभ्यः प्राग्दिव्यतीयेषु अर्थेषु ण्य इति प्रत्ययः प्रवर्तते। पश्यन्तु, प्राग्दिव्यतीयेषु अर्थेषु नाम तेन दीव्यति खनति जयति जितम् इति यत् सूत्रं वर्तते तस्मात् सूत्रात् पूर्वं बहवः अर्थाः निर्दिष्टाः सूत्रकारेण। यथा तस्य अपत्यं, तत्र जातः, तत्र भवः, सास्य देवता, तेन रक्तम्, एवं बहवः अर्थाः निर्दिष्टाः। तेषु तेषु अर्थेषु एते एव प्रत्ययाः प्रवर्तन्ते। यथा दिति इति शब्दः अस्ति तर्हि दितेः अपत्यं दैत्यः, दितिना निर्वृत्तं दैत्यं, दितौ भवः दैत्यः
दितेः जातः दैत्यः एवं सर्वेषु अर्थेषु ण्या इत्येव प्रत्ययः प्रवर्तते, अन्यः प्रत्ययः न प्रवर्तते। अवगतम्? नाम एते सामान्य प्रत्ययाः सन्ति। इदानीम् एकं सूत्रम् आगमिष्यति अग्रे। किं तत् सूत्रम् इति चेत् वदामि। सूत्रं प्रायः भवति तस्यापत्यम्, एवं स्मरामि अहं। तस्यापत्यम् इति सूत्रम्। तस्यापत्यम् इति सूत्रात् पूर्वं एतान्येव सूत्राणि सन्ति। कानि सूत्राणि? दित्यादित्यादित्यपत्युत्तरपदान्यः, उत्सादिभ्योहि, स्त्री पुंसाभ्यां नयस्नयो भवनात्, एते प्रत्ययाः सन्ति। तर्हि इदानीम् एते प्रत्ययाः प्राग्दीव्यतीयेषु सर्वेषु अर्थेषु एते एव प्रत्ययाः प्रवर्तन्ते। अयं विशेषः अस्ति। तत् सूत्रम् एकवारम् उक्त्वा अग्रे पुनः गच्छामि। सूत्रम् उत्सादिभ्यो इति सूत्रपर्यन्तम् अस्ति। पश्यन्तु, नाम सूत्रं प्राग्दीव्यतोण् सूत्रम् अस्ति खलु, अधिकारसूत्रं। तस्मात् अग्रे अश्वपत्यादिभ्यश्च इति सूत्रं वर्तते, दित्यादित्यादित्यपत्युत्तरपदान्यः इति सूत्रं वर्तते। पुनः अस्मिन् सूत्रे वार्तिकानि सन्ति बहूनि। तानि वार्तिकानि अस्माभिः अद्य अध्येतव्यानि। तैः वार्तिकैः येभ्यः प्रातिपदिकेभ्यः ये प्रत्ययाः विहिताः ते सर्वे एवं उत्सादिभ्यो इति एकं सूत्रम् अद्यैव अध्येष्यामहे। तदपि सूत्रं तत्र पर्यन्तं यावन्तः प्रत्ययाः येभ्यः प्रातिपदिकेभ्यः विहिताः ते एव प्रत्ययाः प्राग्दीव्यतीयेषु अर्थेषु प्रवर्तन्ते। अतः एतेषां प्रत्ययानां निर्देशात् परम् एवं वदति अयम् इति अपत्यादि विकारान्तार्थ साधारणाः प्रत्ययाः। साधारणाः प्रत्ययाः, दीस् आर् दि कामन् प्रत्ययास्। अर्थः यः कश्चिद् वा भवतु, तत्र जातः, तत्र भवः, तस्य अपत्यं, तेन निर्वृत्तं, सास्य देवता, संस्कृतं भक्षाः, यत्किञ्चिद् वा भवतु, तेषु अर्थेषु प्रत्ययास्तु एते एव प्रवर्तन्ते। इदानीम् अद्य दित्यादित्यादित्यपत्युत्तरपदान्यः इति सूत्रे कतिचित् वार्तिकानि पठितानि सन्ति कौमुद्यां। तानि वार्तिकानि इदानीम् अस्माभिः द्रष्टव्यानि सन्ति। पश्यामः। पश्यन्ति खलु इदानीम् अत्र? दित्यादित्यादित्यपत्युत्तरपदान्यः, दिति अदिति आदित्य इत्येतेभ्यः समर्थेभ्यः प्रातिपदिकेभ्यः पत्युत्तरपदाच्च प्रातिपदिकात् प्राग्दीव्यतीयेष्वर्थेषु ण्यः प्रत्ययो भवति इति सूत्रार्थः अस्ति अयम्। भवतु। इदानीं वार्तिकानि। यमाच्च इति काशिकायाम्। अयं सिद्धान्तकौमुदी ग्रन्थः षोडशे शताब्दे विरचितः, 16th century। तदानीम् अयं ग्रन्थः रचितः। अस्य ग्रन्थस्य रचनात् पूर्वम् अष्टाध्याय्याः सूत्राणाम् अर्थं कथं जानन्ति स्म जनाः इति चेत् काशिका इति ग्रन्थः कश्चित् आसीत्। किम् अस्ति इदानीमपि? सूत्रक्रमेण तत्र व्याकरणं वर्तते। सिद्धान्तकौमुद्यां प्रक्रियाक्रमेण सूत्राणि भवन्ति। नाम अस्माभिः एकः शब्दः स्वीक्रियते, तस्य शब्दस्य साधनार्थं, तस्य रूपस्य निर्माणार्थं अस्माकं अन्यत्र स्थितम् अष्टाध्याय्याम् अन्यत्र स्थितं यद्यत् सूत्रम् आवश्यकं तत्तदेकत्र आनीयते। प्रक्रियायाः अयं प्रकारः अस्ति। किन्तु अष्टाध्यायी क्रमः कश्चित् अस्ति। तेन क्रमेण सर्वेषां सूत्राणाम् अर्थाः एवं एकैकस्य सूत्रस्य बहूनि उदाहरणानि
काशिकायां दत्तानि सन्ति। भवन्तः जानन्ति हुएन्सांग इति कश्चित् चीन देशस्य यात्री अस्माकं देशं प्रति आगतः 6 शताब्दे। हर्षवर्धन इति कश्चित् राजा आसीत् 6 शताब्दे 6th सेंचुरी। तस्मिन् समये अस्माकं देशं प्रति हुएन्सांग आगतः। सः स्वग्रन्थे एवं लिखति, काशिकायाः सः किं वदति इति चेत् अष्टाध्यायी क्रमेण अत्र बालाः व्याकरणं पठन्ति आदौ, गुरुकुलं प्रविश्य विद्यालयं प्रविश्य अत्र छात्राः पूर्वं व्याकरणस्य अध्ययनं कुर्वन्ति अष्टाध्यायी क्रमेण इति सः लिखति। काशिकायाः विषयेपि सः लिखति हुएन्सांग। तर्हि तस्मिन् समये काशिका द्वारा एव अध्ययनं भवति स्म। तत्र सौभाग्यं किम् इत्युक्ते मयापि अष्टाध्यायी क्रमेण व्याकरणम् अधीतम् अस्ति। भवतु तर्हि इदानीं नाम काशिकादिग्रन्थाः भवतु। तर्हि एतावता काशिकायाम् इदं वार्तिकम् अस्ति। किं वार्तिकं? यमाच्चा इति काशिकायाम्। इदं वार्तिकं महाभाष्ये न दृश्यते, किन्तु काशिकाकारः यः वर्तते सः इदं वार्तिकं पठति। द्वितीय इत्यादित्य पत्युत्तर पदान्यः इत्यत्र यमाच्चा इति काशिकायां याम्यः, यमस्य अपत्यं याम्यः, यम इति प्रातिपदिकात् ण्या इति प्रत्ययः। यम ण्या, ण्या इत्यस्य किं शिष्यते? या। ण्या प्रत्ययः णित् वर्तते। अत उपधायाः इति सूत्रेण वृद्धिः, यस्येति च इति अकारलोपः, याम्यः इति रूपं जातम्। सूत्रद्वयमेव मुख्यमस्ति अत्र। याम्यः इत्यत्र अर्थः यः कश्चित् भवितुमर्हति। तेन दीव्यति खनति जयति जितम् इति सूत्रात् पूर्वं पूर्वं ये योग्याः अर्थाः याम्यः इति शब्दस्य भवितुमर्हन्ति। यमस्य अपत्यम् इति भवितुमर्हति, यमेन दृष्टं साम इत्यपि भवितुमर्हति, यमेन निर्वृत्तम् इत्यपि भवितुमर्हति, यमे जातः इति भवितुमर्हति, यमे भवः इति भवितुमर्हति, यत्किंचित्। तर्हि यम शब्दस्य याम्यः इति शब्दस्य योग्यः यः यः अर्थः भवति तस्मिन् तस्मिन् अर्थे यम इति प्रातिपदिकात् ण्या इति प्रत्ययः। यदि यमस्य अपत्यम् इति वदामि चेत् यमस्य अपत्यम् इति लौकिकविग्रहवाक्यं, यमाङस् ण्या इति अलौकिकविग्रहवाक्यं। यमेन निर्वृत्तम् इति वदामि चेत् यमाटा, यमेन तृतीय एकवचनं खलु, यमाटा ण्या। यमः देवता अस्य इत्यस्मिन् अर्थे यमासु ण्या। एवं विग्रह नाम लौकिक विग्रहवाक्ये या विभक्तिः भवति सा एव विभक्तिः अस्माभिः अलौकिक विग्रहवाक्ये प्रयोक्तव्या। यमस्य अपत्यं चेत् यमाङस् ण्या, यमेन निर्वृत्तम् इति चेत् यमाटा ण्या। टा इति प्रत्ययः, टा इति प्रत्ययः। ता इति प्रत्ययः। तर्हि यमेन निर्वृत्तं, यमेन इति तृतीया विभक्तिः अस्ति, तर्हि टा इति प्रत्ययः आनेतव्यः आदौ अलौकिक विग्रहवाक्ये। यमाटाण्या, यमस्य अपत्यम् इति चेत् यमाङस्ण्या। अनन्तरं कृत्तद्धित समासाश्च इति प्रातिपदिकसंज्ञा, सुपो धातु प्रातिपदिकयोः सुब्लुक्। किमवशिष्टं? यमाण्या। ण्या इत्यस्य किमवशिष्यते? या। कथं? ण्या इत्यत्र णकारस्य इत्संज्ञा भवति। केन सूत्रेण इति चेत् चुटु, चुटु इति एकं सूत्रम्।
चु इत्युक्ते चवर्गः, टु इत्युक्ते टवर्गः। प्रत्ययस्य आदौ टवर्गस्य कोऽपि वर्णः अस्ति चेत्, प्रत्ययस्य आदौ चवर्गस्य कोऽपि वर्णः अस्ति चेत् तस्य संज्ञा क्रियते चुटु इति सूत्रेण। तर्हि ण्या इति प्रत्ययः, तस्य प्रत्ययस्य आदौ टवर्गस्य पञ्चमवर्णः अस्ति णकारः, तस्य संज्ञा चुटु इति सूत्रेण। तस्य लोपः किमवशिष्टं या, यमा या। ण्या प्रत्ययः णित् वर्तते, णित्, ण इत्यस्य सह णित्, इत्संज्ञा कृता खलु नकारस्य, अतः ण्या प्रत्ययः णित् वर्तते। णित् अस्ति इति कृत्वा अत उपधायाः णिति परे अत उपधायाः इति न क्षन्तव्यः, तद्धितेष्वचामादेः, अत उपधायाः इति सूत्रं न, तद्धितेष्वचामादेः, तद्धित प्रत्यये परे अचामादेरचः वृद्धिः स्यात्। कीदृशे तद्धित प्रत्यये परे? ङिति णिति। प्रत्ययः ङित् वा भवेत् णित् वा भवेत्, तर्हि ण्या प्रत्ययः णित् वर्तते। तर्हि णिति तद्धित प्रत्यये परे अचामादेरचः वृद्धिः। यमा इत्यत्र आदिः अच् वर्तते, यकारोत्तरवर्ती अकारः, तस्य वृद्धिः इत्युक्ते आकारः, अकारस्य वृद्धिः आकारः। किमर्थं? यदा अस्माभिः उच्यते वृद्धिः तदानीं झटिति वृद्धिरादेच् इति सूत्रम् आगच्छति। The formula comes itself automatically because this is a software. अष्टाध्यायी कथं वर्तते? सॉफ्टवेयर वत् अस्ति। यदा अस्माभिः उच्यते वृद्धिः भवति, झटिति वृद्धिरादेच् इति सूत्रम् आगत्य बोधयति वृद्धि इत्युक्ते किम्। आ ऐ औ एतेषां त्रयाणां वृद्धिसंज्ञा अस्ति इति वदति। तर्हि एकस्य स्थाने एकः आदेशः करणीयः। तर्हि आदेशाः सन्ति त्रयः, आ ऐ औ। एतेषु त्रिषु कः भविष्यति अकारस्य स्थाने इति चेत् आकारः एव भविष्यति। किमर्थम् इति चेत् आकारः इज द मोस्ट सूटेबल which can be replaced. नाम अकारस्य स्थाने आकारः सदृशतमः अस्ति। अस्य निर्णयं कः करोति? स्थानेन्तरतमः इति सूत्रं करोति। पश्यन्तु, तर्हि प्रोसेस् इति वर्तते, प्रक्रिया इति या वर्तते सा एवं भवति। इदानीम् अवगतं? तर्हि यम यकारोत्तरवर्तिनः अकारस्य स्थाने वृद्धिः इत्युक्ते आकारः, याम या। इदानीम् एकं सूत्रं वर्तते यस्येति च। अनेन सूत्रेण याम मकारोत्तरवर्ती यः आकारः तस्य लोपः। किमवशिष्टं? याम या, याम्य। सु प्रत्ययः कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञा, अनन्तरं सु प्रत्ययः ससजुषोरुः खरवसानयोर् विसर्जनीयः। किं रूपं जातं? याम्यः इति रूपं जातम्। रुद्राध्यायं ये जानन्ति ते स्मरेयुः। नमो याम्याय च क्षेम्याय च इति अस्ति वा न वा? रुद्राध्यायं ये जानन्ति अस्ति महोदय। रुद्राध्याये नमो याम्याय च क्षेम्याय च इति वर्तते। भवतु भवतु। तर्हि प्रक्रिया अवगता खलु? प्रक्रिया अवगता याम्यः इत्यस्य? अग्रे गच्छामः। कोऽपि प्रश्नः नास्ति याम्यः इत्यत्र? इदानीम् अग्रे गच्छामः। महोदय, एकः प्रश्नः अस्ति, पृच्छामि वा? तर्हि वार्तिकम् इत्युक्ते कस्यापि सूत्रस्य एक्स्प्लेनेशन् खलु? तर्हि वार्तिकम् एकस्मिन् एव ग्रन्थे इति अस्ति इति तु नास्ति। काशिकायां भवितुं शक्नोति, कौमुद्यां भवितुं शक्नोति इति वा? न, भवता आदौ किं पृष्टं प्रथमं? न, यथा अहं जानामि, वार्तिकम् इत्युक्ते कस्यापि सूत्रस्य तस्य एक्स्प्लेनेशन् अथवा तस्य न एक्स्प्लेनेशन् न। वार्तिकस्य लक्षणं किमस्ति आदौ लिखितं खलु भवता मया उक्तं चेत्?
आम् महोदय। नाम इदानीं पश्यतु, याम्यः इति प्रयोगः दृश्यते लोके, किन्तु सूत्रकारेण यम इति प्रातिपदिका तृणीया प्रत्ययः कुत्रापि न निर्दिष्टः। आम्। तस्य बुद्धौ अयं विषयः नागतः स्यात्, किन्तु तस्य तेन बहु बृहत् कार्यं कृतम्। he has handled a huge project. अनन्तरं स्वशिष्याय तेन दत्तम्, अत्र किमपि अवशिष्टम् अस्ति चेत् योजयतु इति। तर्हि तस्य शिष्यः यमाच्च इति वा यम इति प्रातिपदिकादपि अयं प्रत्ययः दृश्यते, तर्हि तेन यमाच्च इति वार्तिकं योजितम्। अस्तु, एवम् अस्ति। तर्हि वार्तिकम् एकस्मिन्नेव ग्रन्थे अस्ति इति तु नास्ति वा? काशिका मध्ये भवितुं शक्नोति। न वार्तिका तर्हि एवम् अस्ति। न वार्तिकानि वस्तुतः महाभाष्ये सन्ति, किन्तु इदानीं महाभाष्ये बहूनां वार्तिकानां प्रत्याख्यानं करोति महाभाष्यकारः। किं वदति इति चेत् अस्य वार्तिकस्य आवश्यकता नास्ति, वार्तिकं विनापि अभीष्टार्थः सिद्ध्यति इति वदति सः। तर्हि केषां वार्तिकानां प्रत्याख्यानं कृतं, केषाम् अङ्गीकारः कृतः इति काशिकायाम् अस्ति तत्सर्वम्। नाम वार्तिकानां शुद्धः पाठः काशिकायां वर्तते। अस्तु, सर्वेषां वार्तिकानां संग्रहः सम्यक् रूपेण काशिकायाम् अस्ति। अस्तु, यतोहि काशिकाकारः प्रतिज्ञायां वदति एवं, स्वस्य ग्रन्थस्य आरम्भे एवं वदति सः, वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः इष्ट्युपसंख्यानवति। उपसंख्यानवति, उपसंख्यानं नाम वार्तिकम् इत्यर्थः। तर्हि सर्वाणि वार्तिकयुक्ता वर्तते काशिका, सर्वेषां वार्तिकानां संग्रहः कृतः। एवं पाणिनेः गणपाठस्य सम्यक् संस्करणं वर्तते, तत् एडिटेड एडिशन गणपाठस्य विषये मया उक्तं खलु। आमां। यथा सर्वादीनि सर्वनामानि इति सूत्रम् अस्ति, सर्वादीनि सर्वनामानि इति सूत्रस्य अर्थम् एवम् उदाहरणम् उक्त्वा काशिकाकारः सर्वादिगणे यावन्तः शब्दाः सन्ति सर्वान् शब्दान् तत्रैव निर्दिशति सः अधः। अस्तु, तत्र शुद्धः पाठः अस्ति। सः वदति अस्माभिः गणपाठस्य सम्यक् अध्ययनं कृत्वा तस्य एडिशन पृथक् संस्करणम् अस्माभिः कृतम् इति सः वदति। एवं अस्ति भवति। महोदय, काशिका रचयिता कः? हू रोट काशिका? हूज द ऑथर ऑफ काशिका? काशिकायाः द्वौ रचयितारौ स्तः, वामन जयादित्यौ। जयादित्येन अर्धा काशिका निर्मिता, अवशिष्टा काशिका वामनेन निर्मिता। महोदय, तत्र प्राइमरी एंड सेकेंडरी एडिशनल एडेंडम। न तथा न हाफ काशिका, काशिकायाः अर्धः भागः, नाम प्रायः चतुर्थाध्यायपर्यन्तम् अथवा पञ्चमाध्यायपर्यन्तं जयादित्येन विरचिता काशिका। अवशिष्टम् अध्यायत्रयम् अध्यायचतुष्टयं वा वामनेन निर्मिता वर्तते। एक प्रश्न वर्तते महोदय, तत्र वार्तिककाररूपेण वयं तु कात्यायनं जानीमः। कात्यायनः एव वर्तते वार्तिककारः, तत्र नास्ति शङ्का। तर्हि वामन जयादित्य विषये वामन जयादित्याभ्याम् अष्टाध्याय्याः सूत्राणां व्याख्या कृता अस्ति। काशिका ग्रन्थः इत्युक्ते अष्टाध्याय्याः सूत्राणाम् अर्थः दत्तः अस्ति। अस्तु, किन्तु वार्तिककार नाम वार्तिकानां रचयिता तु कात्यायनः खलु? कात्यायनः एव। अन्ये नामधेयं वररुचिः। तस्य नामान्तरं वररुचिः अस्ति इति वदन्ति, कात्यायनः वररुचिः एवं। तर्हि वार्तिकानि काशिकायां सन्ति इति तु सत्यं नास्ति वा? न, काशिकायां संग्रहः अस्ति वार्तिकानां भोः।
अस्तु, काशिका केवलं सङ्ग्रहः अस्ति, परन्तु न वार्तिकानां विषये सङ्ग्रहः अस्ति, किन्तु सूत्रार्थस्तु मौलिकः अस्ति। जयादित्येन एवं वामनेन अर्थः कृतः अस्ति सूत्राणां। So Mahodaya, so can we think of Kashika as a combination of Vartikas for different sutras? Is that right? The authentic edition, we can say. Okay. Kashika is the authentic edition about Vartikas and Ganapatha. अवगतम्? अवगतम्, आं महोदय। कस्मिन् गणे के शब्दाः सन्ति ज्ञातव्यं चेत् काशिकायाः तत्तत् सूत्रं पश्यन्तु। सर्वादिगणः द्रष्टव्यश्चेत् सर्वादीनि सर्वनामानि इति गणं पश्यन्तु। एवं भवतु। अग्रे गच्छामः। आम्। यमाच्च इति काशिकायां याम्यः। यमस्य अपत्यं यमाच्च सूत्रेण ण्या प्रत्ययः भवतु। पृथिव्या यायौ इदानीम् इदम् अन्यत् वार्तिकं वर्तते। पृथिवी इति प्रातिपदिकात् ञा इति प्रत्ययः अञ् इति प्रत्ययः द्वौ प्रत्ययौ प्रवर्तेते प्राग्दीव्यतीयेषु अर्थेषु। पश्यन्तु। पार्थिवा पार्थिवी, पार्थिवा पार्थिवी रूपद्वयम्। अर्थः कः अस्ति? पृथिव्याः अपत्यम् इति वा भवतु, पृथिव्यां जाता इति वा भवतु, पृथिव्यां भवा इति वा भवतु, पृथिवी देवता अस्याः इति वा भवतु। यः यः अर्थः योग्यः वर्तते वाक्यानुगुणं। यस्मिन् वाक्ये पार्थिवा अथवा पार्थिवी इति शब्दः प्रयुक्तः, तस्य वाक्यस्य यः अर्थः योग्यः वर्तते सः अर्थः अस्माभिः विग्रहवाक्ये वक्तव्यः। अवगतम्? तर्हि इदानीं पार्थिवा पार्थिवी इति रूपद्वयं साधनीयम्। पृथिवी इति प्रातिपदिकात् इञा इति प्रत्ययः, इञा पृथिवी इञा, पृथिव्याः अपत्यम् इति चेत् ङस् प्रत्ययः आगच्छति। पृथिवी ङस् इञा। कृत्तद्धित समासश्च प्रातिपदिक संज्ञा, सुपो धातु प्रातिपदिकयोः सुब्लुक्। सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुब्लुक् कथं भवति एकवारं मां बोधयन्तु भवन्तः। कृततद्धित समासाश्च इति सूत्रेण प्रातिपदिकं भवति, तदनन्तरं प्रातिपदिकं भवति। प्रातिपदिकं कथम् अस्ति इदं? कृततद्धित समासाश्च इति सूत्रेण खलु पृथिव्याः तद्धित अस्ति। अपत्यं पुमान् तद्धित अस्ति खलु अत्र? कः अस्ति तद्धितः? पृथिवी नस् ण्य प्रत्ययः। य इति प्रत्ययः तद्धितः अस्ति इति कृत्वा तद्धितान्तस्य प्रातिपदिक संज्ञा भवति। तद्धितान्तस्य प्रातिपदिक संज्ञा भवति चेत् इदानीं प्रातिपदिकस्य अवयवः वर्तते ङस्, तस्य लुक् भविष्यति सुपो धातु प्रातिपदिकयोः इति सूत्रेण। भवतु। इदानीं पृथिवी इञा इति अवशिष्टम्। इञा इत्यत्र यकारस्य इत्संज्ञा केन सूत्रेण वदन्तु? चुटु चुटु इति सूत्रेण। समीचीनं। चवर्गस्य पञ्चमवर्णः खलु प्रत्ययस्य आदौ वर्तते, अतः तस्य इत्संज्ञा, तस्य लोपः। इञा इत्यस्य किमवशिष्टम् इदानीम्? आ। पृथिवी आ। इदानीम् इञा प्रत्ययः इत् वर्तते, तद्धितः अस्ति। तद्धितेष्वचामादेः। तद्धिते इत् प्रत्यये परे अचामादेरचः वृद्धि। पृथिवी इत्यत्र आदिः अच् वर्तते ऋकारः। ऋकारस्य स्थाने वृद्धि इत्युक्ते आकारः भवति। ऋकारस्य वृद्धि इत्युक्ते आकारः भवति। उरण्रपरः इति एकं सूत्रम् अस्ति। ऋकारस्य स्थाने यदा अकारः भवति, इकारः भवति, उकारः वा भवति, तदानीं सः रपरः भवति। रपरः नाम
रेफः अपि तत्र परः भवति अवयवरूपेण, तर्हि ऋकारस्य स्थाने आकारः जातः, आकारः रेफसहितः भविष्यति। तर्हि ऋकारस्य स्थाने किं रूपं जातं? पार्, पार्थिवी। पृथिवी इति प्रातिपदिकात् खलु या इति प्रत्ययः, तर्हि वृद्धिः जाता उरन् रपरः, रपरत्वं, पार्थिवी आ। इदानीं यस्येति च इति एकं सूत्रम्, अनेन सूत्रेण आ इत्यस्य लोपः, पार्थिव आ इति गतः, इया इत्यस्य आ इति तथैव अस्ति, पार्थिव आ, पार्थिवा। अजाद्यतष्टाप् इति एकं सूत्रम्, अनेन सूत्रेण स्त्रियां टाप् प्रत्ययः, टाप् इत्यस्य किं शिष्यते? आ। पुनः यस्येति च इति अकारलोपः, पार्थिवा इत्यत्र अकारः अस्ति खलु, सः पुनः गच्छति, टाप् प्रत्ययस्य आकारः तत्र आगच्छति। किं रूपं जातं? पार्थिवा इति रूपं जातं। पुरुषश्चेत् पार्थिवः, स्त्री चेत् पार्थिवा। अवगतम्? सन्देहः नास्ति कोऽपि? न कोऽपि नास्ति। भवतु, अग्रे गच्छामः। इदानीं पार्थिवी सन्देहः अस्ति। पृच्छतु। क्षम्यताम्, तद् रूपद्वयं योग्यमस्ति वा? अवश्यं, पार्थिवी। रूपद्वयं, रूपद्वयम् एव, रूपद्वयं लोके प्रयुज्यते, अतः सूत्रकारेण प्रत्ययद्वयं, वार्तिककारेण प्रत्ययद्वयं विहितम्। ओह, एवं। लोके नाम शिष्टलोके। शिष्टाः साधुशब्दविषये प्रमाणम्। भवतु। अस्तु, धन्यवादः। पार्थिवा, पार्थिवी। पार्थिवी इति कथं पश्यामः? अत्रापि पृथिव्याः अपत्यम्। अहम् अन्यमर्थं वदामि। पृथिवी देवता अस्याः इति वदामि अहम्। अस्याः, अस्याः नाम अस्याः ऋचः, ऋचः नाम ऋग्वेदस्य मन्त्रस्य, ऋग्वेदस्य कश्चित् मन्त्रः वर्तते, तस्य मन्त्रस्य देवता वर्तते पृथिवी। तर्हि विग्रहवाक्यं किमुच्यते मया? पृथिवी देवता अस्याः, अस्याः। पार्थिवी स्त्रियां खलु रूपं साधनीयम्, अतः अस्याः इति वदामि। यदि पार्थिवः इत्येव रूपं साधनीयं तर्हि पृथिवी देवता अस्य इति वदिष्यामि। किं भेदः अवगम्यते? स्त्रीलिङ्गं पुल्लिङ्गं। नाम यदि यः शब्दः अस्माभिः साधनीयः अस्ति तद्धितान्तः, सः स्त्रियाम् अस्ति चेत् विग्रहवाक्येपि तथैव, विग्रहवाक्यमपि तथैव वक्तव्यम्। इदानीम् अपत्यार्थः वक्तव्यश्चेत् पृथिव्याः अपत्यं स्त्री पार्थिवा, पार्थिवः इति चेत् पृथिव्याः अपत्यं पुमान्, एवं एवं वक्तव्यम्। भवतु। पार्थिवी, पृथिवी इति भगवद्गीतायां सर्वत्र पार्थ पार्थ इति श्रीकृष्णेन उक्तं खलु। पार्थ इत्यत्र तु पृथायाः अपत्यं पार्थः। पृथा इत्युक्ते सा कुन्ती, कुन्ती अन्यनाम, कुन्त्याः नाम पृथा इति आसीत्। पृथायाः अपत्यं पुमान् पार्थः। पृथा also is तद्धितान्तम् only, right, महोदय? न, पृथा इति स्त्रियाः नाम वर्तते, तद्धितान्तं नास्ति। पृथ्वी, पृथ्वी, it's nothing to do with पृथ्वी, पृथा? न, पृथिवी शब्देन सह पार्थ शब्दस्य सम्बन्धः नास्ति। पार्थ शब्दस्य सम्बन्धः पृथा इत्यनेन सह वर्तते। पृथायाः अपत्यं पार्थः। भवतु। तर्हि पृथिव्या यायौ। इदानीम् अञ् प्रत्ययस्य उदाहरणं पश्यामः। पृथिवी इति प्रातिपदिकात् अञ् प्रत्ययः। मया उच्यते पृथिवी देवता अस्याः, सास्य देवता इत्यस्मिन् अर्थे अञ् प्रत्ययः। पृथिवी अञ्।
ऐ ऐ इत्यस्यापि आ इति शिष्यते, ऐ इत्यस्य आ इति शिष्यते। कथम्? ऐ इत्यत्र यकारस्य इत्संज्ञा हलन्त्यम् इति सूत्रेण, तस्य लोपः। किमवशिष्टम्? आ। पृथिवी आ। मध्ये विद्यमानः यः प्रत्ययः तस्य तु लुक् जातः पूर्वमेव, सुपो धातु प्रातिपदिकयो इति सूत्रेण। तर्हि किं जातम् इदानीं? पृथिवी आ। इदानीम् ऐ प्रत्ययः तद्धितः वर्तते, यित् वर्तते। तद्धितेष्व अचामादेः। तद्धिते यित् प्रत्यये परे अचामादेरचः वृद्धिः स्यात्। पृथिवी इत्यत्र आदिः यच् वर्तते ऋकारः, पकारोत्तरवर्ती ऋकारः, तस्य स्थाने वृद्धि इत्युक्ते आकारः भवति। ऋकारस्य स्थाने यः अण् भवति, अण् नाम प्रकृते आकारः, तस्य सः रपरः भवति। तर्हि किं रूपं जातम्? आर्। पार्थिवी आ। इदानीं पुनः सूत्रं वर्तते यस्येति च। अनेन सूत्रेण पार्थिवी इत्यत्र यः ई इति ईकारः तस्य लोपः। किं जातं? पार्थिव आ, पार्थिव। इदानीं पुनः अस्माभिः रूपं किं साधनीयमस्ति? पार्थिवी इति रूपं साधनीयं खलु। तर्हि एतावता पार्थिवा इत्येव रूपं जातम्। The word is not yet ready for usage. प्रयोगस्य कृते एतावता योग्यता नागता तस्य। तर्हि इतोपि किं कार्यं करणीयं? पार्थिवा इत्यस्य पुनः प्रातिपदिकसंज्ञा। केन सूत्रेण? कृत्तद्धितसमासाश्च। किमर्थम्? अयं शब्दः तद्धितान्तः अस्ति। कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञा। प्रातिपदिकसंज्ञा जाता। किं रूपं जातं? पार्थिवा। इदानीं सूत्रं वर्तते टिड्ढाणै द्वयसज्दग्नै मात्रस्तय ठक्ठैकैकवरपः इति एकं सूत्रम्। एकवारमपि जि तस्य सम्पूर्णं लेखनं मास्तु, केवलं सूत्रस्य आरम्भः वदतु जि। टिड्ढाणै द्वयसज्दग्नै मात्रस्तय ठक्ठैकैकवरपः इति एकं सूत्रम्। पश्यन्तु, अत एव मया उक्तम्, दिस् इस् टोटली आर्टिफिशियल लैंग्वेज which has created to make the words. टिड्ढाणै इत्यादि सूत्रम् अस्ति। अनेन सूत्रेण नीप् इति कश्चित् प्रत्ययः, नीप् मया पूर्वम् उक्तं खलु, स्त्री प्रत्ययः, नीप् ङीष् ङीन् टाप् डाप् चाप्, ति इति प्रत्ययः, उङ् इति कश्चित् प्रत्ययः उक्तं खलु, स्त्री प्रत्ययाः सन्ति। तर्हि अयं नीप् इति कश्चित् प्रत्ययः अस्ति। किमर्थं नीप् प्रत्ययः भवति इति चेत् सूत्रं यद्वर्तते तेनैव सूत्रेण उच्यते। ऐ प्रत्ययः यस्य अन्ते भवति तस्मात् स्त्रीत्वे द्योत्ये ङीप् स्यात्। पार्थिवी इति शब्दात् यः अर्थः उच्यते सः अर्थः स्त्री वर्तते। अतः स्त्री रूपस्य अर्थस्य द्योतनाय स्त्री प्रत्ययाः प्रवर्तन्ते। अत्र बहु विज्ञानमस्ति पुनः स्त्री प्रत्ययाः कथं प्रवर्तन्ते इति। तद् इदानीं वक्तुं न शक्यते मया, भवन्तः नावगमिष्यन्ति च, समयः अपि नास्ति पर्याप्तः, इदानीमेव नावगमिष्यन्ति तद्विषये। भवतु, तर्हि इदानीं किं रूपं जातं? पार्थिवा ङीप्। ङीप् इत्यत्र ङीप् इति उपदेशः खलु, आद्योच्चारणम्। उपदेशे अन्त्यं हल् इति स्यात्, पकारस्य इत्संज्ञा, ङकारस्यापि इत्संज्ञा। केन सूत्रेण? ङकारस्य इत्संज्ञा केन सूत्रेण भोः? लशक्वत् तद्धिते। समीचीनं समीचीनं, साधु साधु। लशक्वत् तद्धिते। प्रत्ययस्य आदौ कवर्गस्य पञ्चमवर्णः अस्ति, तस्य इत्संज्ञा, लोपः, तस्य लोपः। किमवशिष्टम्? ई। पार्थिवा ई। पुनः यस्येति च। पार्थिव इत्यत्र वकारोत्तरवर्ती यः अकारः तस्य लोपः। पार्थिव ई, पार्थिवी। जातं रूपम्? किन्तु मम इतोपि प्रश्नः अस्ति।
पार्थिवी इति रूपं जातं किन्तु प्रयोगः कर्तुं शक्यते वा अस्य? न कर्तुं शक्यते। किमर्थम्? इतोपि सुप्रत्ययः अवशिष्टः। नाम पार्थिवी इति शब्दः सिद्धः तद्धितान्तः, किन्तु अस्य पदत्वम् एतावता नागतम्। The word Parthivi has not owned the padatvam yet. इदानीं यावत् पार्थिवी इति शब्दस्तु सिद्धः, किन्तु तस्य पदत्वं नागतम्। यस्य शब्दस्य पदत्वं नास्ति तस्य प्रयोगः न करणीयः, अपदं न प्रयुञ्जीत। किमपि यानं वर्तते, निर्माण्यां तस्य निर्माणं भवति, फैक्ट्री, तत्र यः अभियन्ता भवति, इंजीनियर, सः अन्ते सर्वं दृष्ट्वा वदति ओके टेस्टेड, तदनन्तरमेव प्रयोगः करणीयः तस्य यानस्य वाहनस्य वा। तद्वदेव अत्रापि ओके टेस्टेड इति कदा भवति? यदा तस्य पदसंज्ञा सिद्ध्यति। पदसंज्ञा कस्य भवति? सुप्तिङन्तं पदम्। पदं नाम शब्दः सुबन्तः वा स्यात् तिङन्तः वा स्यात्, तदानीं तस्य पदत्वम् आगच्छति। तर्हि पार्थिवी इत्यत्र इदानीम् अस्माभिः किं करणीयमस्ति? सु प्रत्ययः आनेतव्यः। पार्थिवी सु, सु इत्यस्य लोपः। हल्न्याभ्यो दीर्घात् सुतिस्य प्रिक्तं हल् इति एकं सूत्रम्। अनेन सूत्रेण सु इत्यस्य लोपः। किं रूपं जातं? पार्थिवी। पार्थिवी इत्यस्य रूपाणि कथं भवन्ति भोः? नदी शब्दवत्, नदी शब्दवत्, कुमारी शब्दवत्। पार्थिवी, पार्थिव्यौ, पार्थिव्यः। पार्थिव्यः मन्त्राः न, मन्त्राः न, मन्त्राः इति चेत् पार्थिवी इति न भवति, पार्थिवाः इति भवति। पार्थिव्यः ऋचः, ऋचः नाम मन्त्राः इत्यर्थः। ऋक् शब्दः स्त्रियां वर्तते, अवगतम्? एवं रूपाणि भवन्ति। दिस् इज द प्रक्रिया। पश्यन्तु कियत् वैज्ञानिकम् अस्ति। सुव्यवस्थित नियमैः कस्यचित् शब्दस्य निर्माणं क्रियते अस्माभिः। तर्हि सुव्यवस्थित नियमानां निर्देशः करणीयश्चेत् तेषां नियमानां परस्पर विरोधः नागच्छेत्, क्लैशिंग। तदर्थं कियती सावधानता अपेक्षते सूत्र निर्माण वेलायाम्। Are you understanding what am I want to say? आम् आचार्य। कियत् गाम्भीर्यम् आवश्यकम् एकैकं सूत्रं रचनीयं चेत्। और बुद्धिः कियती तीक्ष्णा अपेक्षते भवतु। तर्हि सिस्टम् एवम् अस्ति, सिस्टम् भवतु। अग्रे देवाद्यययौ इदमपि वार्तिकं वर्तते। देवा इति प्रातिपदिकात् यञ् प्रत्ययः प्रवर्तते, अञ् प्रत्ययः प्रवर्तते, प्राग्दिव्यतीयः। देवस्य अपत्यम् अथवा देवस्य इदम्, तस्येदम्, देवस्य इदम्, whichever it may be, देवस्य इदम्, देवस्य इदम्, देवे जातम्, देवात् आगतम्, यत्किमपि प्राग्दिव्यतीयः अर्थः स्यात्। यञ् प्रत्ययः देवा इति प्रातिपदिकात् यञ्, देवस्य अपत्यम् अथवा देवात् आगतम् इति वदामः भोः। देवात् आगतम्, देव इति प्रातिपदिकात् यञ् प्रत्ययः। देवा, देवात् पंचमी खलु, देवा ङसि यञ्, सुपो धातु प्रातिपदिके सुब्लुक्। देवा यञ्, यञ् इत्यस्य किं शिष्यते? या। यञ् प्रत्ययः ङित् वर्तते, तद्धितेषु अचामादेः। अचामादेः रचः वृद्धि। देवा इत्यत्र आदिः च वर्तते, एकारः। वृद्धि इत्युक्ते त्रयः वर्णाः आगच्छन्ति, आ ऐ औ। एकारस्य सदृशतमः ऐकारः अस्ति इति स्थानेन्तरतमः इति सूत्रं निर्णयं करोति। तर्हि दैव य, यस्येति चैति अकारलोपः, वकारोत्तरवर्तिनः अकारस्य लोपः। किं रूपं जातं? दैव्य।
अनन्तरं पुनः प्रातिपदिकसंज्ञा कृत्तद्धितसमासाश्च प्रातिपदिकसंज्ञायां सु प्रत्ययः सु इत्यस्य स्थाने अमादेशः अतोम् इति सूत्रेण अमि पूर्वः इति पूर्वरूपं देवं यथा धनम् इति रूपं भवति तद्वत् दैव्यम् इति रूपं भवति मनुर्भव जनया दैव्यं जनं मन्त्रः अस्ति ऋग्वेदे अयं मन्त्रः अस्ति मनुर्भव जनया दैव्यं जनम् इति चतुर्थः पादः वर्तते ऋग्वेदस्य कस्यचित् मन्त्रस्य मनुर्भव जनया दैव्यं जनम् भवतु तर्हि दैव्यम् इति प्रयोगः दैवं देवस्य इदं दैवं शिवसंकल्प सूक्तं वर्तते यजुर्वेदे स्मरन्ति खलु तस्य सूक्तस्य प्रथमः मन्त्रः एवं वर्तते यज्जाग्रतो दूरमुदैति दैवम् दैवं देवस्य इदम् अथवा देवेन निर्वृत्तं यत्किंचित् महोदय निर्वृत्तम् इत्युक्ते exactly निर्वृत्तम् इत्युक्ते निष्पादितं बनाया अस्तु भवतु तर्हि इदानीं देव इति प्रातिपदिकात् अञ् प्रत्ययः अञ् प्रत्ययः अञ् इत्यस्य किं शिष्यते आ अञ् प्रत्ययः इत् अस्ति खलु इदानीं पुनः पुनः अहं सर्वाणि सूत्राणि न वदिष्यामि यतोहि पुनः तदेव सुपो धातु प्रातिपदिकयोः इति आगच्छति अन्यत् सर्वं पूर्ववत् पुनः पुनः नोच्यते इदं सर्वम् एकवारम् उक्तं बुद्धौ धारणीयम् तर्हि देवा अञ् अञ् प्रत्ययः इत् वर्तते तद्धितेषु वचामादे एकारस्य वृद्ध्या इकारः यस्येति च दैव पुनः प्रातिपदिकसंज्ञायां सु प्रत्ययः सु इत्यस्य स्थाने अमादेशः अतोम् इति सूत्रेण अमि पूर्वः इति पूर्वरूपं दैवम् इति रूपं जातम् दैवं महान् विवादः महान् अस्मिन् विषये किमस्ति वादविवादः वर्तते डिबेट संस्कृतशास्त्रेषु दैवं बलीयः वा पुरुषार्थः वा विधिपौरुषम् इति ग्रन्थः अपि अस्ति कश्चित् केनचित् पण्डितेन लिखितः भाग्यं बलीयः वा पुरुषार्थः बलीयान् वा एवं महान् विचारः अस्ति अस्मिन् विषये पुरुषार्थः अत्र किम् उक्तं चेत् पुरुषार्थः इत्युक्ते तत्र पुरुषार्थः इत्युक्ते प्रयत्नः मनुष्यस्य प्रयत्नः बुद्धिपूर्वक प्रयत्नः बुद्धिपूर्वकं प्रयत्नः पुरुषार्थः इत्युच्यते मनुष्यः कदाचित् बहु पुरुषार्थं करोति चेदपि फलं न प्राप्नोति और कदाचित् तावन्तं श्रमं न करोति चेदपि फलं प्राप्नोति तर्हि केचित् दैववादिनः सन्ति केचित् पुरुषार्थवादिनः सन्ति भाग्यवशात् एव भवतु किन्तु एवं नास्ति भाग्यमपि कस्य परिणामः अस्ति पुरुषार्थस्य एव खलु आमां प्रयत्नेन एव तर्हि तर्हि अतः एवं वक्तुं न शक्यते पुरुषार्थवादिनः ये सन्ति तेषां तर्कः प्रबलः अस्ति विधिवादिनाम् अपेक्षया दैववादिनाम् अपेक्षया पुरुषार्थवादिनां पक्षः प्रबलः अस्ति यतोहि दैवम् इत्युक्ते भाग्यं भाग्यस्य निर्माणमपि पुरुषार्थादेव भवति पूर्वजन्म कृतं कर्म तद्दैवम् इति कथ्यते इति अस्ति इदानीम् अस्मिन् जन्मनि न दृश्यते चेत् पूर्वजन्मनि कृतं स्यात् तथा किमपि अतः एवम् अस्मिन् विषये महान् नाम इदानीं नीतिशतकं वर्तते भर्तृहरेः तत्र कस्मिंश्चित् श्लोके सः दैवस्य समर्थनं करोति कस्मिंश्चित् श्लोके सः
पुरुषार्थस्य समर्थनं करोति एवम् उभयथा श्लोकाः दृश्यन्ते। भवतु अग्रे गच्छामः। एकः सन्देहः अस्ति, हा, क्षम्यताम्। हा। तत्र दैव्यमस्ति, दैवं च सुस्थाने अं कथं नपुंसकलिङ्गम् अस्ति वा? इदानीं उच्यते दैवं नपुंसक दैवः इत्यपि प्रयोक्तुं शक्यते, दैवम् इत्यपि प्रयोक्तुं शक्यते। विशेष्यं यदि पुल्लिङ्गे अस्ति तर्हि दैवः इति वक्तव्यम्। ओहो, एवं। विशेष्यं यदि स्त्री नपुंसकलिङ्गे अस्ति चेत् दैवम् इति वक्तव्यम्। विशेष्यं स्त्रियाम् अस्ति चेत् किं वक्तव्यम्? दैव्या। दैवी, दैवी। दैवी। चिड्ढाणै इति सूत्रेण नीप् अयन्तं खलु, अयन्तात् प्रातिपदिकात् स्त्रियां नीप्। दैवी, दैवी वाक् इति उच्यते। संस्कृतं नाम दैवी वाग् अन्वाख्याता महर्षिभिः। तर्हि महोदय दैव ऐ प्रत्ययस्य स्त्री न वाक् इति विशेष्यं स्त्रियाम् अस्ति खलु, दैवी वाक्। यै प्रत्ययस्य स्त्रीलिङ्ग दैव्या वा? यै प्रत्यय ययन्तात् तु दैव्या वा? किम्? दैव्या? न दैव्या इति न, दैव्यम् इत्यस्य दैव्या इति भवति। दैव्या अथवा दैवी? दैवी इति अञ् प्रत्ययश्चेत् दैवी। सत्यम्, अस्तु। यदि यञ् प्रत्ययश्चेत् दैव्या। भवतु अग्रे गच्छामः। बहिषष्टिलोपो यञ् च। बहिस् इति प्रातिपदिकम् अस्ति, तस्मात् प्रातिपदिकात् यञ् प्रत्ययः प्रवर्तते प्राग्दिव्यतीयः टिलोपः। बहिस् इति यत् प्रातिपदिकं वर्तते तस्य यः टि इति भागः तस्य लोपः। एवञ्च अनेन सूत्रेण अनेन वार्तिकेन कार्यद्वयं क्रियते। यञ् प्रत्ययः अपि विधीयते बहिस् इति प्रातिपदिकात्, एवं बहिस् इत्यत्र यः टी भागः अस्ति तस्य लोपः अपि क्रियते। टी भागः इत्युक्ते किं पश्यामः। बहिषष्टिलोपो यञ् च बाह्यः। बाह्यः, बाह्यः इति शब्दः प्रयुज्यते खलु अस्माभिः। बहिर्भवः बाह्यः। बाह्य प्रयत्नः। अवश्यम् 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 बाह्य प्रयत्नः। अयं मनुष्यः बाह्यः वर्तते, औट्सैडर्। अवगतम्? एवं प्रयोगाः सन्ति बाह्यः। तर्हि तत्र इदमेव वार्तिकं वर्तते बाह्यः इत्यत्र प्रक्रियायां। कथं? बहिस् इति शब्दः अस्ति। बहिस् इति शब्दात् प्राग्दिव्य इदानीं बहिर्भवः इति स्वीकुर्मः। बहिर्भवः, तत्र भवः इत्यस्मिन् अर्थे बहिस् इति प्रातिपदिकात् यञ् प्रत्ययः। बहिस् यञ्, यञ् इत्यस्य या इति शिष्यते। बहिस् इत्यत्र टी भागः यः वर्तते तस्य लोपः। बहिस् इत्यत्र टी भागः कः अस्ति भोः? टी इत्युक्ते किम्? अस्माकं ज्ञानम् अस्ति वा? नास्ति? इदानीं यः वैयाकरणः नास्ति सः टी इति श्रुत्वा टी काफी इति किमपि चिन्तयेत्, किन्तु एकैकस्य शास्त्रस्य एकैका शब्दावली भवति, टर्मिनालजी। तर्हि व्याकरणे टी इत्युक्ते अचोन्त्यादि। इदानीं बहिस् इत्यत्र अचां यः समुदायः अस्ति, अचां नाम अज्वर्णानां। कः कः समुदायः अस्ति? बकारोत्तरवर्ती अकारः वर्तते एकः, बहिस् हकारोत्तरवर्ती इकारः वर्तते। अवगतम्? तर्हि बहिस् इत्यत्र अज्वर्णानां यः समुदायः
तस्मिन् समुदाये अन्तिमः अच् यः वर्तते, बहिस् इत्यत्र अन्तिमः अच् कः वर्तते भोः? सकारः। इकारः। इकारः। सकारस्तु हल् अस्ति, न तु अच्। आमामामाम्। तर्हि बहिस् इत्यत्र अज्वर्णानां समुदाये यः अन्तिमः अच्, सः अन्तिमः अच् यावतां वर्णानाम् आदौ वर्तते। कस्य कस्य आदौ वर्तते? हिस्, हकारस्य एवं सकारस्य। तर्हि न हकारस्य सकारस्य न, सकारस्य पूर्वं वर्तते। सकारस्य एव। आम्, केवलं सकारस्य पूर्वं। सकारात्। तर्हि इस् इत्यस्य टि संज्ञा अस्ति इदानीं। राजन् इति स्वीकुर्मः चेत् अतः अन् इति अन्तिम टि भवति, तादृशमेव अत्रापि। एवम् एवं राजन् इत्यत्र अन्, राजन् इत्यत्र अन्तिमः अच् वर्तते, जकारोत्तरवर्ती अकारः। सः यस्य आदौ वर्तते नकारात्, तस्य सम्पूर्णस्य समुदायस्य टि संज्ञा भवति। अवगतम्? तर्हि इदानीं बहिस् इत्यत्र टि भागः वर्तते इस्, तस्य लोपः जातः। किमवशिष्टं? बह्। यञ् प्रत्ययस्य या, यञ् प्रत्ययः तद्धितः वर्तते ञित्, तद्धिते श्वचामादेः। आद्यचः वृद्धि, बकारोत्तरवर्तिनः अकारस्य वृद्धि। किं रूपं जातं? बाह् या, बाह्य। सु प्रत्ययः ऋत्व विसर्गौ बाह्यः इति रूपं जातम्। वही षष्ठी लोपो यही च इति सूत्रेण यही प्रत्ययः। क्षम्यताम्, एकः प्रश्नः। बहिर्भव अस्य अलौकिक विग्रहवाक्यं किम्? अलौकिक विग्रहवाक्यं वा? बहिस्सु यै इति वा? बहिर्भव सु इति न वक्तव्यं, ङि इति वक्तव्यं। यतोहि अत्र अस्माभिः तत्र भवः इत्यस्मिन् अर्थे प्रत्ययः विहितः। तत्र, तत्र इति सप्तम्यन्तनिर्देशः खलु? आम्। तर्हि बहिस् ङि इति वक्तव्यम्। परन्तु बहिर्भव मध्ये बहिः तु सप्तमी नास्ति खलु? अस्ति। न इदानीं तथा सप्तमी नास्ति, नाम सप्तमी नास्ति इत्युक्ते इदम् अव्ययं खलु। महोदय, अत्र सूत्रस्य अर्थः कः? बहिषष्टिलोपो। बहिषः, बहिषः टिलोपः यञ् च। बहिषः, बहिष् इति प्रातिपदिकात् यञ् प्रत्ययः भवति, तस्य टिलोपश्च भवति इति वार्तिकस्य अर्थः। अवगतम्? पुनरेकवारं। बहिस् इति प्रातिपदिकात् बहिषः टिलोपः, बहिस् इति प्रातिपदिकस्य टिलोपः भवति, एवं तस्मात् यञ् प्रत्ययः अपि भवति। अवगतम्। अग्रे पश्यामः। ईकक्च, ईकक्च बहिस् इति प्रातिपदिकात् ईकक् इति प्रत्ययः अपि भवति, प्राग्दिव्यतीयः। और टिलोपः भवत्येव पूर्ववत्। ईकक् इत्यस्य किं शिष्यते? ईका। बहिस् ईका, टिलोपः, इस् इत्यस्य लोपः। किमवशिष्टं? बह् ईका। ईकक् प्रत्ययः कित् वर्तते। किति च इति सूत्रम्। किति च तद्धिते कित् प्रत्यये परे अचामादेरचः वृद्धि। बह इत्यत्र आदिः च वर्तते, बकारोत्तरवर्ती अकारः। बाह् ईका, बाहीका। अवगतम्? बाहीकः इति रूपं जातम्। अग्रे गच्छामः। एतावता किम्? अवगतं जी। एतावता अस्माभिः एकस्य पुटस्य अध्ययनं कृतम् अद्य। पश्यन्तु। स्थाम्नो अकारः, स्थामन् इति कश्चित् शब्दः वर्तते। स्थामन्, एकं रहस्यं वदामि, शृण्वन्तु ध्यानेन। अध्यापनवेलायां रहस्यानाम् उद्घाटनं भवति।
स्थाम्नः स्थामन् इति शब्दः अस्ति खलु? आम् नकारान्त नपुंसकलिङ्गम्। नपुंसकलिङ्गम्। आङ्ग्लभाषायां स्टामिना इति पदम् अस्ति किं भोः? स्टामिना इति शब्दस्य इति शब्दः स्थामन् इति शब्दात् आगतः। अश्वत्थाम्नः अश्वत्थामा इत्यत्र तु अश्व इव स्थामा यस्य, घोड़े के समान जिसकी शक्ति है, स्थामा शक्ति, स्टैमिना। एवमस्ति वा? ओ एवम् अध्यापनवेलायां बुद्धौ स्फुरन्ति मम बुद्धौ ईदृशाः विषयाः। छात्रान् वदामि, मम इदानीं ये छात्राः सन्ति आसन् पूर्वं गतवर्षे शास्त्री द्वितीयवर्षे, तेषां कृते ईदृशाः शतशः शब्दाः उक्ताः, आङ्ग्लशब्दाः येषां मूलं संस्कृतम्, अध्यापनवेलायाम् उदाहरणरूपेण आगतम्। तैः लिखिताः यदि ते शब्दाः तर्हि सङ्ग्रहः कर्तुं शक्यते, न लिखिताः चेत् गताः ते शब्दाः इत्यर्थः। भवतु। तर्हि स्थाम्नः अकारः अश्वत्थामः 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 इत्यत्र अश्वत्थामन् इति प्रातिपदिकम्। पश्यन्तु, अश्वत्थामः इति रूपं साधनीयं खलु? आम्। तर्हि अश्वत्थामन् इति प्रातिपदिकात् आ इति प्रत्ययः। स्थाम्नः अकारः आ इति प्रत्ययः, अश्वत्थामन् आ। इदानीं टी भागस्य लोपः, टी भागस्य लोपः। किमवशिष्टम्? अश्वत्थाम आ, अश्वत्थाम सुप्रत्यय विसर्गे अश्वत्थामः इति रूपं जातम्। अत्र विग्रहवाक्ये किं महोदय? अश्वत्थाम्नः अपत्यं यत्किंचित् प्राग्दीव्यतीयः अर्थः यः कोऽपि। अस्तु अस्तु। तर्हि अश्वत्थाम अत्र स्थाम्न इति अस्ति वा उत्तरपदम्? स्थाम इति अस्ति, प्रिशोदरादित्वात् सस्यतः। एकं सूत्रं वर्तते, प्रिशोदरादीनि यथोपदिष्टम्। तेन सूत्रेण स्थामा इत्यत्र यः सकारः वर्तते तस्य सकारस्य तकारादेशः। तर्हि जातम् अश्वत्थामा इति। तर्हि अश्वत्थामा मध्ये अपि समासः अस्ति। नाम अत्र बहुव्रीहि समासः भवति। अश्व इव स्थामा यस्य, बहुव्रीहि समासः। अश्वस्य इव। एतत् उपमा। महोदय, स्थामा वा या థామా వా సకారం ఉంటుందా ఫస్ట్ లో? స్థామానా థామానా? నా అంటే ఆ పదం విడిగా వాడినప్పుడు స్థామ, కానీ అశ్వ అనే శబ్దంతోని కలిపి వాడినప్పుడు సకారానికి తకారం అయిపోతుంది, ప్రిశోదరాదిని యథోపదిష్టం అనే సూత్రం చేత। విసర్గ సంధి, విసర్గ సంధి నాస్తి, సంధి నాస్తి, అయం కేవल आदेशः, सकारस्य स्थाने तकारः, तकारः आदेशः। अस्तु, संधि नास्ति। अवगतं? नाम स्थामा इति स्वतन्त्रः शब्दः अस्ति। स्थामा, स्थामानौ, स्थामानः। अवगतं? स्थामा इत्युक्ते स्टामिना। स्थामा, स्थामानौ, स्थामानः, स्थामानं, स्थामानौ, स्थाम्नः, स्थाम्ना, स्थामभ्यां, स्थामभिः
एवं रूपाणि भवन्ति। आत्मनिव आत्मा भवतु, आत्मनः आत्मा साम्नः इति न, आत्मा इति न, आत्मा इति न। आत्मा आत्मा इत्यस्य पंचम्यां षष्ठ्यां किं रूपं भवति? आत्मनः स्थामन् इत्यस्य स्थामनः स्थामनः इति न भवति, स्थाम्नः इति भवति। अतः किञ्चित् भेदः अस्ति, अतः व्याकरणम् अध्येतव्यम्। अतः व्याकरणस्य प्रातिपदिकं स्थामन् प्रातिपदिकं वा? स्थामन् इति प्रातिपदिकं। किन्तु यदा अश्वत्थामा इति शब्दस्य यदा प्रयोगः क्रियते तत्रापि स्थामन् इति शब्दः अस्ति, किन्तु तदानीं सकारस्य स्थाने तकारादेशः भवति। त्रिशोदरादीनि यथोपदिष्टम् इति सूत्रेण तस्यैव निर्देशः एवं कृतः अस्ति कौमुद्यां। त्रिशोदरादित्वात् सस्यतः, सस्य नाम सकारस्य तः तकारादेशः। 6309 भवतु यत्किञ्चित्। षष्ठाध्यायस्य तृतीयपादस्य सूत्रं वर्तते तत्। तत् सूत्रम् अहम् इदानीं स्पृशामि चेत् सम्पूर्णः समयः गच्छति भवताम्। महान् विषयः अस्ति, महान् विषयः अस्ति तत्र। व्याकरणस्य सम्पूर्णं रहस्यं सीक्रेट् तत्र उद्घाटितमस्ति भाष्यकारेण महाभाष्ये। वेरी इंट्रेस्टिंग महोदय। भवतु तर्हि भवतु इदानीम् अग्रे। भावार्थे तु लुग्वाच्यः। इदानीम् अस्माभिः उक्तम् अयम् आ इति प्रत्ययः प्राग्दिव्यतीयेषु अर्थेषु भवति इति अस्माभिः पठितम्। प्राग्दिव्यतीयेषु अर्थेषु तत्र भवः इति अपि एकः अर्थः वर्तते। तर्हि भावार्थे यः आ इति प्रत्ययः भवति तस्य तु लुक् भवति। पुनः महोदय यदा नाम अश्वत्थामः इत्यस्य विग्रहवाक्यं अश्वत्थाम्नः अपत्यम्, अश्वत्थाम्ना निर्वृत्तः, एवं यत्किञ्चित् भवितुमर्हति। किन्तु इदानीम् अश्वत्थाम्नि भवः इति विग्रहवाक्यं यदि उच्यते मया, अश्वत्थाम्नि भवः, अश्वत्थामा में होने वाला, अवगतम्? तदानीं यः प्रत्ययस्तु अयमेव भविष्यति, किन्तु अर्थाः भिन्नाः भिन्नाः खलु प्राग्दिव्यतीयाः। तर्हि तत्र यदा भवार्थे अयं प्रत्ययः क्रियते आ इति प्रत्ययः, तदानीं तस्य प्रत्ययस्य लुक् भवति। लुक्, लुक् नाम प्रत्ययस्य अदर्शनम्। अवगतम्? तर्हि भोः प्रत्ययः, प्रत्ययस्य यदि अदर्शनमेव करणीयमस्ति तर्हि विधीयते किमर्थम् इति प्रश्नः जायते वा न वा? तस्य समाधानम् इदमस्ति, भवार्थः आवश्यकः खलु अस्माकम्, भवार्थः अस्माकम् आवश्यकः। तर्हि सः कथम् आगमिष्यति? प्रत्ययः क्रियते चेदेव खलु। भोः प्रत्ययः क्रियते चेत् तस्य अदर्शनं किमर्थं करोति इति चेत् लोके तथा प्रयोगः अस्ति। अवगतम्? लोके तथा प्रयोगः अस्ति। नाम लोके अश्वत्थामा इत्यस्य अश्वत्थाम्नि भवः इत्यर्थे प्रयोगः अस्ति, किन्तु तत्र अश्वत्थामः इति रामशब्दवत् रूपं तु न भवति तस्य। अश्वत्थामा अश्वत्थामानौ अश्वत्थामानः इति वत् रूपाणि भवन्ति। पश्यन्तु इदानीम् अत्र पश्यन्तु साफ्ट्वेयर कथं कार्यं करोति। लौकिकदृष्ट्या प्रत्ययविधानस्य आवश्यकता नास्ति। लोके तु अश्वत्थामा इति शब्दः प्रयुज्यते। अश्वत्थाम्नि भवः इत्यस्मिन् अर्थे अश्वत्थामा इति शब्दः प्रयुज्यते। लौकिकाः ये सन्ति तेषां कृते अत्र आ इति प्रत्ययः आगच्छति, किन्तु तस्य लुक् भवति इति कथनस्य आवश्यकता नास्ति। किन्तु सः लोके यः जनः वर्तते सः अत्र आ इति प्रत्ययः आगच्छति, तस्य लुक् भवति इत्यादिकं सर्वं न जानाति। किञ्च
अश्वत्थामा इति शब्दः भवार्थे अस्ति इति तु जानाति सः, किन्तु तर्हि अस्माभिः इदानीं लोके तथा अस्ति इति कृत्वा व्याकरणे प्रत्ययः एव न करणीयः वा इति चेत् न, अस्माभिः प्रत्ययः करणीयः, तस्य लुक् करणीयः। किमर्थम्? बिकास् दिस् इस् ए प्रोसेस्, वी हैव टू गो थ्रू दिस् प्रोसेस्, दट्स् व्हाई आई एम सेइंग दिस् इस् द सॉफ्टवेयर। भोः अवगच्छन्ति न? किम् अहं किं वक्तुम् इच्छामि, अवगच्छन्ति? लोके कश्चित् जनः अस्ति, इदानीं प्रयोगद्वयमस्ति। एकः प्रयोगः वर्तते अश्वत्थामः, द्वितीयः प्रयोगः वर्तते अश्वत्थामा। अश्वत्थामः इत्यत्र प्रत्ययः जातः, तस्य लुक् नास्ति, लुक् नास्ति नाम प्रत्ययः भवति, किन्तु अश्वत्थामा इति यः आकारान्त यः प्रयोगः अस्ति, आकारान्तं यत् पदं, तस्य यः प्रयोगः अस्ति लोके, अश्वत्थाम्नि भवः इत्यस्मिन् अर्थे एव लोके प्रयोगः अस्ति। एवं आकारान्तम् अश्वत्थामा इति शब्दं लोके यः जनः प्रयुङ्क्ते, अवैयाकरणः अपि सः अपि जानाति अत्र भवार्थः अस्ति। तर्हि लोके यदि सः प्रत्ययं कृत्वा तस्य प्रत्ययम् अकृत्वापि यदि भावार्थम् अवगच्छति, तर्हि अस्माभिः व्याकरणे इदानीं भावार्थे प्रत्ययः करणीयो वा? करणीयः, आवर्ते अपि करणीयमेव, करणीयः, किन्तु लोके प्रयोगः नास्ति चेत् कृत्वा लुकं करिष्यामः, किन्तु करिष्यामः अवश्यम्, because this is the integrated part of the process. अवगतम्? तर्हि महोदय प्रक्रिया अश्वत्थाम्नि भव, अत्र टेः भाग लोप, अकारस्य लोप, तर्हि प्रातिपदिकम् अश्वत्थाम् इति न न, अत्र टी भागस्य लोपः न भविष्यति। ओ अस्तु, न भवति वा? अत्र टी भागस्य लोपः न भविष्यति। यदि टी भागस्य लोपः अभविष्यत् तर्हि इदमपि रूपम् अश्वत्थामः इत्येवमेव अभविष्यत्। अश्वत्थाम भवति खलु, तत्र अकारस्य लोपः भवति। न न न न, अश्वत् न न न भवति, अश्वत्थामन् इति अस्ति खलु, अस्तु, सुप्रत्ययः आगच्छति, अस्तु, अनन्तरम् उपधा दीर्घः भवति, अश्वत्थामा, अस्तु, अश्वत्थामा, अश्वत्थामानौ, अश्वत्थामानः। तर्हि पूर्वस्मिन् प्रत्यये कृते अश्वत्थामः इति पदं भवति, इदानीम् अश्वत्थामा इति भवति। एवं भवतु। इदानीं समयः कः अस्ति भोः? अहं तु समयं न अवबुध्यामि। 7:20 इतोपि 10 निमेषाः सन्ति। लोम्नो अपत्येषु बहुष्वकारः। लोमन् इति शब्दः यस्य प्रातिपदिकस्य अन्ते वर्तते, लोमन्, लोमन् इति शब्दः यस्य प्रातिपदिकस्य अन्ते वर्तते, तस्मात् प्रातिपदिकात् बहूनि अपत्यानि, चिल्ड्रन्, चैल्ड् इति न, चिल्ड्रन् इत्यस्मिन् अर्थे चैल्ड चिल्ड्रन अनयोः भेदम् अवगच्छन्ति खलु? सिंगुलर प्लूरल। तर्हि चिल्ड्रन इत्यस्मिन् अर्थे अकारः प्रत्ययो भवति, अकारः नाम आ इति प्रत्ययः भवति। पश्यन्तु कथम् अयं वार्तिककारः अपि सामान्यः नास्ति। कथं सामान्यः नास्ति पश्यन्तु, अग्रे भवन्तः ज्ञास्यन्ति, अग्रे भवन्तः ज्ञास्यन्ति। अयं किं वदति? बहूनि अपत्यानि इत्यस्मिन् अर्थे एव आ इति प्रत्ययः भविष्यति। यदि एकम् अपत्यम् अथवा अपत्यद्वयं, तदानीम् आ इति प्रत्ययः न भविष्यति। यः प्रत्ययः साधारणरीत्या प्राप्नोति सः भविष्यति तदानीम्। एकं यदि अपत्यम् अथवा अपत्यद्वयं,
तदानीम् ईये इति कश्चित् प्रत्ययः अस्ति सः भविष्यति। किन्तु यदा बहूनि अपत्यानि विवक्षितानि तदानीं तु आ इति प्रत्ययः भविष्यति। कथं पश्यन्तु इदानीं बाह्वादीयोपवादः। बाह्वादीयोपवादः नाम बाह्वादिभ्यश्च इति एकं सूत्रम् अग्रे आगमिष्यति। तेन सूत्रेण उडुलोमन् इति प्रातिपदिकात् ईय इति प्रत्ययः विहितः। तस्य प्रत्ययस्य अपवादभूतः अयं प्रत्ययः। किन्तु कस्मिन् अर्थे अपवादभूतः? बहूनि अपत्यानि इत्यस्मिन् अर्थे। एकम् अपत्यं चेत् अयम् अपवादप्रत्ययः न भवति, अपत्यद्वयं चेत् अयम् अपवादप्रत्ययः न प्रवर्तते। किन्तु बहूनि अपत्यानि इत्यस्मिन् अर्थे आ इति प्रत्ययः ई प्रत्ययस्य अपवादभूतः। अवगतम्? तर्हि इदानीं परिणामः कः भविष्यति? व्हाट विल बी द रिजल्ट इति चेत् एकवचने द्विवचने अन्यादृशं रूपं भविष्यति, बहुवचने अन्यादृशं रूपं भविष्यति। पश्यन्तु सॉफ्टवेयर। कथं पश्यामः? बाह्वादीयोपवादः उडुलोमाः। उडुलोमाः उडूनि इव लोमानि यस्य। उडूनि इति जानन्ति वा? उडूनि इत्युक्ते नक्षत्राणि। उडूनि इव लोमानि यस्य। कश्चित् वर्तते पुरुषः, उडुलोमन् इति पितृकृतं नाम तु न भवति। पिता स्वस्य पुत्रस्य नाम एवं करोति वा कश्चित्? उडूनि इव लोमानि यस्य। निक्नेम प्रतीयते इदं तु। लोम इत्युक्ते किं महोदय? शरीरे लोमानि सन्ति खलु अस्माकं। भवतु वेंट्रुकल। हाँ, वेंट्रुकल वा। इदानीं कस्मिन् अर्थे तस्मिन् काले अयं प्रयुक्तः इति इदानीं वक्तुं न शक्यते अस्माभिः। भवतु। तर्हि एतानि सर्वाणि नामानि रूढानि भवन्ति। एवमेव निरुक्तम् अस्ति खलु। निरुक्ते एकः आचार्यः अस्ति, तस्य नाम वर्तते चर्मशिराः। चर्मशिराः इत्यस्य को अर्थः? चर्मशिरसि यस्य, यानी जिनके सिर पर चमड़ा दिखता है, बाल उड़ गए हैं सारे। अथवा एवं भवितुमर्हति, अयं चर्मशिरा नामकः यः आचार्यः अयं शीतप्रदेशे निवासं कुर्वन् स्यात्। तर्हि शीतप्रदेशे शैत्यात् शिरसः रक्षार्थं चर्म स्थापयन्ति खलु शिरसि। तादृशः कश्चित् आचार्यः स्यात्। किम् अवगच्छन्ति? तर्हि चर्मशिरा इति कश्चित् पिता स्वस्य पुत्रस्य नाम करोति वा? न करोति। अतः अहं वदामि चर्मशिरा इति निक्नेम वर्तते। एवमेव उडुलोमन् इति कश्चित् वर्तते। अष्टवक्रः अपि तादृशमेव खलु निक्नेम? अष्टावक्रः। अष्टावक्रः इति पिता स्वस्य पुत्रस्य नाम करोति वा कोऽपि अष्टावक्रः इति? परन्तु तत्र कृतमेव, समाजेन कृतं तन्नाम, पित्रा न कृतम्। अस्तु, भेदः अस्ति अयम्। आम् आम् आम्। समाजकृतं नाम इव खलु निक्नेम भवति। आम् आम्। वेंकटेश्वर इत्यस्य वेंकी इति वदन्ति। वेंकी इति वदन्ति। एवं बहूनि नामानि सन्ति। नारायण नाम तु नट् भवति। सूर्यनारायण इत्यस्य सूरि इति वदन्ति। एवं सन्ति नामानि। भवतु। तर्हि इदानीम् उडुलोमन् इति प्रातिपदिकम्। यदि आ इति प्रत्ययः करणीयः अस्ति तर्हि भवता विग्रहवाक्ये बहुवचनम् अवश्यं प्रयोक्तव्यम्। यतोहि अयम् आ इति प्रत्ययः बहुवचने एव प्रवर्तते। तर्हि उडुलोम्नः अपत्यानि बहुवचनं प्रयुक्तं मया।
उडुलोम्नः अपत्यानि बहूनि इत्यस्मिन्नर्थे उडुलोमन् इति प्रातिपदिकात् आ इति प्रत्ययः। उडुलोमन् आ अन् इति टी भागः अस्ति अत्र, तस्य लोपः। उडुलोम आ इत्यस्य आ प्रत्ययस्य आकारः अस्ति एव। उडुलोम आ उडुलोम जस् प्रत्ययः सु औजस् रामाः इति यथा भवति तद्वत् उडुलोमाः इति रूपं भवति। तर्हि एकम् अपत्यं चेत् औडुलोमिः। अतः पृच्छति बहुषु किम्, नाम बहूनि अपत्यानि इत्यर्थः विवक्षितश्चेदेव आ इति प्रत्ययः। यदि एकम् अपत्यम् अथवा अपत्यद्वयं तर्हि ईय प्रत्ययः भवति चेत् औडुलोमिः इति रूपं भवति। अर्हि इव न श्रूयते आचार्य। न नेट्वर्क् भग्नम् अभवत्। जालपुटस्य भग्नम् अभवत्। युष्मान् एकवचने द्विवचने हरिशब्दवत् रूपाणि, बहुवचने रामशब्दवत् रूपाणि। ओ अस्तु अस्तु। किं भोः एवमस्ति। औडुलोमिः औडुलोमी उडुलोमाः, औडुलोमिम् औडुलोमी उडुलोमान्, औडुलोमिना औडुलोमिभ्याम् उडुलोमैः, औडुलोमये औडुलोमिभ्याम् उडुलोमेभ्यः। बहुवचने सर्वत्र रामशब्दः। अस्तु अस्तु, आम् आम् आम्। एकवचने द्विवचने ईय प्रत्ययः बाह्वादिभ्यश्च इति सूत्रेण। तदानीं हरिशब्दवत् रूपाणि। अवगतम्? आं जी। इदानीम् इतोपि एकं वार्तिकम् अवशिष्टमस्ति। गोरजादि प्रसंगे यत् गोः अजादि प्रसंगे यत्, अजादि प्रसंगे नाम गो इति प्रातिपदिकात् अजादि प्रत्ययः यः यः प्राप्नोति। अजादि नाम अण् प्रत्ययः वा अञ् प्रत्ययः वा आ इति प्रत्ययो वा यः कश्चित्, एते सर्वे प्रत्ययाः अजादयः खलु। तर्हि अजादि प्रत्ययस्य यत्र यदा यदा प्रसंगः कार्यम् नाम विधिः भवेत्। तर्हि गव्यम् तत्र विकल्पेन गोः भवति वा? अपत्यम् अजादि प्रसंगे विकल्पेन भवति वा? अजादि न विकल्पेन न भवति, नित्यमेव भवति। प्राग्दिव्यतीय पर्यन्तं, ततः अग्रे अन्ये ये अर्थाः निर्दिष्टाः तेषु अर्थेषु तु यः यः प्रत्ययः निर्दिष्टः सः भवति। तर्हि प्राग्दिव्यति इति अर्थेषु यत्र यत्र अजादि प्रत्ययः अस्ति तत्र गोः इति प्रातिपदिकात् यत् प्रत्ययः आगच्छति। अजादि प्रत्ययः गोः इति प्रातिपदिकं न, गो इति प्रातिपदिकं। गो क्षम्यतां। गो इति प्रातिपदिकात् यत् प्रत्ययः भविष्यति। अजादि प्रसंगे, प्रसंगः नाम प्राप्तिः, यत्र यत्र अजादि प्रत्ययः प्राप्नोति प्राग्दिव्यतीयेषु अर्थेषु तत्र तत्र यत् प्रत्ययः भविष्यति गो इति प्रातिपदिकात्। तर्हि गो इति प्रातिपदिकात् यत् प्रत्ययः, यत् इत्यस्य किं शिष्यते? या गो या वान्तो यि प्रत्यये, यकारादौ प्रत्यये परे
ओकारस्य वान्तादेशः, वान्त इत्युक्ते ओ इत्यस्य अव् यान्तवान्तदेशसन्धिः किं रूपं जातं? वा एचोयवायावः न, वान्तो इ प्रत्यये, वान्तो इ प्रत्यये, ई प्रत्यये यकारादौ प्रत्यये परे यत् प्रत्ययः यकारादिः अस्ति, यकारादौ प्रत्यये परे ओदौ तोः वान्तादेशः स्यात्। तर्हि अत्र ओकारः अस्ति, ओकारस्य स्थाने अव् इति जातं। किं रूपं जातं? गव्यम्। अजादि प्रसंगे किं? गोभ्यो हेतुभ्यः आगतं गोरूपं। पश्यन्तु, गोरूपम् इत्यत्र यः अर्थः निर्दिष्टः, कः अर्थः? हेतु मनुष्येभ्योऽन्यतरस्यां रूप्यः तथा आगतः। पश्यन्तु, यथा तत्र जातः, तत्र भवः, तस्य पत्यम् इत्यादयः अर्थाः सन्ति, तद्वदेव तथा आगतः, केम् फ्रम् देयर इत्यस्मिन् अर्थेऽपि प्रत्ययाः भवन्ति। अयम् अर्थः प्राग्दिव्यतीयः अस्ति, किन्तु अस्मिन् अर्थे अजादि प्रत्ययः नास्ति। अस्मिन् अर्थे रूप्य इति कश्चित् प्रत्ययः भवति। नाम कियती सावधानता अपेक्षते एकैकस्य सूत्रस्य वार्तिकस्य वा निर्माणार्थं। पश्यन्तु, इदानीं गोरूप्यः इति रूपं, गोरूपम् इति रूपं, गोरूप्यम् इति रूपं साधनीयमस्ति। गोरूप्यम्, अत्र टङ्कणदोषः अस्ति, गोरूपम् इति नास्ति, गोरूप्यम् इति रूपम् अस्ति तत्र। तद्बुद्धौ स्थापयन्तु। टङ्कणदोषः कृतः छात्रेण। गोभ्यो हेतुभ्यः आगतं गोरूप्यम् इति रूपं साधनीयमस्ति अस्माभिः। तर्हि गोरूप्यम् इत्यत्र प्रत्ययः कः अस्ति भोः? रूप्य इति प्रत्ययः। अयमपि प्राग्दिव्यतीये अर्थे एव प्रवर्तते, किन्तु अयम् अजादिः नास्ति, हलादिः वर्तते। अत्रापि कदाचित् यत् प्रत्ययः स्यात्, अत्र तु न इष्यते। तदर्थं किम् उक्तं वार्तिककारेण? अजादि प्रसंगे एव यत् भवति इत्युक्तं। रूप्य प्रत्ययस्तु हलादिः, अतः अत्र यत् प्रत्ययः न भविष्यति। यः प्रत्ययः प्राप्नोति स एव भविष्यति। कः प्राप्नोति? रूप्य इति प्रत्ययः। गोमयं, गोर्विकारः, गोमयं, मयट् प्रत्ययः। गोमयं जानन्ति खलु? कौडङ्क, आमाम्, कौडङ्क, गोमयं। गोर्विकारः, तस्य विकारः इत्यस्मिन् अर्थे मयट् प्रत्ययः भवति। गोश्चपुरीशे इति एकं सूत्रं, तेन सूत्रेण मयट् प्रत्ययः भवति गो इति प्रातिपदिकात्। अयमपि अजादिः नास्ति, हलादिः वर्तते। अतः अत्रापि यत् प्रत्ययः नास्ति, यः प्रत्ययः अस्ति स एव भविष्यति। मयट्, गोमयम् इति रूपं जातम्। एतावता अस्माभिः अद्य बहवः विषयाः ज्ञाताः। कति पुटानि अधीतानि इति विषयः अस्माभिः न चिन्तनीयः। विषयः कियान् ज्ञातः तत्र अस्माकं दृष्टिः स्यात्। भवतु, पुनः अग्रे सोमवासरे मिलामः। इदानीं केऽपि प्रश्नाः सन्ति चेत् प्रष्टुं शक्यन्ते। केऽपि प्रश्नाः सन्ति वा? जी, व्याकरणविषये किञ्चित् अन्यवर्गस्य एतत् अस्माकं पाठयितुं शक्नोति वा? व्याकरणविषये बहु सम्यक्तया उक्तवान्, अतः एव अहं पृच्छामि। न कोऽपि प्रश्न इदानीं मया यः पाठः अध्यापितः अथवा पूर्वं समासविषये यद् अध्यापितं तत्र केऽपि प्रश्नाः सन्ति चेत् पृच्छन्तु। अस्तु महोदय, तत्र तथिताः प्रायः विशेषणरूपेण सत्यं, प्रायः सर्वे न, प्रायः विशेषणरूपेण एव भवति। दाशरथी इति विशेषणमेव अस्ति खलु? दाशरथी इति विशेषणं वर्तते। आञ्जनेयः इति विशेषणं वर्तते। अञ्जनायाः अपत्यं, दशरथस्य अपत्यम्, एतानि सर्वाणि विशेषणानि भवन्ति। ये साक्षात्
प्रातिपदिकरूपे इत्युक्तौ ये विशेषणरूपेण न भवन्ति तत्र किम् उदाहरणम्? गोमयम् इति पठितं खलु इदानीं? गोमयं विशेषणम् अस्ति वा? एवं गोमयं विशेषणं नास्ति खलु, अतः मया प्रायः इति पदं प्रयुक्तम्। एवं अस्तु, धन्यवादः। आचार्य, प्रक्रिया भवान् उक्तवान् खलु विस्तरेण, तद् कुत्र प्राप्नोतुं शक्नोति? कुत्रापि न प्राप्यते भोः, मम बुद्धौ अस्ति तद्, कुत्रापि न प्राप्यते। हरि ओम्। कथय। एते सर्वे वार्तिकानि खलु? एतानि सर्वाणि वार्तिकानि। किन्तु टङ्कने सूत्रेण यै इति सूत्रार्थः इति लिखितं सत्यं। सूत्रार्थः इत्युक्ते कौमुदी अस्ति खलु, कौमुद्यां द्वितीयपत्युत्तरपदान्यः इति सूत्रम् उक्त्वा सूत्रार्थम् उक्त्वा तस्य अधः वार्तिकानि दत्तानि। सूत्रार्थः इति यद् लिखितं खलु तद् वस्तुतः दिति इति शब्दः अस्ति, तस्मात् पूर्वम् आगच्छेत्। छात्रेण तथा टङ्कनं कृतं, टङ्कने किञ्चित् परिवर्तनं करणीयम्। एतानि सर्वाणि वार्तिकानि सन्ति। यमाच्च स्थूलाक्षरैः सन्ति खलु वार्तिकानि सन्ति, यमाच्च पृथिव्या यायौ इति सर्वाणि। धन्यवादः। गुरुजी धन्यवादः, नमस्कारः। अस्तु अस्तु, अवगतं जी। महान् प्रमोदः, महान् प्रमोदः। भवन्तः अवगच्छन्ति चेत् अहं सन्तोषम् अनुभवामि। अभिनन्दनानि। Sure, we are enjoying your class. Thank you. अस्तु अस्तु, वेरी इंट्रेस्टिंग। धन्यवादः जी, शुभदिनं, शुभरात्रिः। अस्तु अस्तु, धन्यवादाः अस्तु सर्वेभ्यः। धन्यवादः।